नमः सर्वेभ्यः सुप्रभातञ्च। अथ भारतीये नाट्यशास्त्रे ध्रुवाविधिः नाम 32तम अध्यायस्य द्वितीयभागं शृणुमः। अत ऊर्ध्वं प्रवक्ष्यामि गायत्री परिकल्पनम् आद्ये पुनरन्ध्ये पादे गुरुणि चेत् ज्ञेया तनुमध्या गायत्रसमुत्था वज्राहतकूडो धातुत्थरसाक्तः एष गिरिराजो भूमिं विशतीव आद्यचतुर्थकौ यत्र गुरु तथा अन्तिमकं भवेत् सा खलु मालिनी दृश्यते पूर्णः पूर्वदिशामुखे ज्योत्स्ना समागतः पूर्णिमाचन्द्रः गुरुयुगमन्ते पदि पदि यस्या इह कथिता सा मकरकशीर्षा इह शिशिरे मदजनने प्रमदवने विचरति वातः लघुनी चतुर्थं चरणे तु यस्याः भवतीह सा वै विमला तु नाम्ना कमलाकरेषु भ्रमरालयेषु मदमुद्वहन् प्रविशति हस्ते यस्यास्युश्चरणे त्रीण्यादौ निधनं दीर्घाणि हतु सा वीथी नाम यथा गर्जन्ति जलदा नृत्यन्ति शिखिनः गायन्ति भ्रमरा रम्यायां प्रावृषि त्रिलघुरादितो यदि च पञ्चमं भवति पादतः प्रकथिता गिरा जलनादं श्रुत्वा कुञ्जरः नदति कानने प्रतिगजाकुलः आद्ये चतुर्थकञ्चाद्यं तथा गुरु यस्यास्तु पादतो ज्ञेया हि सा जला एषा हि माहदं विक्षिप्तपत्रं दृष्ट्वा पादपं हंसी प्ररुदिता त्रीण्यादौ यदि स्युत्यन्ते द्वे च दीर्घे ज्ञेया सा विधिज्ञैर्नाम्ना वै सुनन्दा एते गर्जन्नोभ्रं चादयन्तः भीमाः कालमेघा उद्वेगं जनयन्ति आद्यचतुर्थे च त्वन्द्यमुपान्त्यं च यत्र गुरूणि स्युः सा ललिता ज्ञेया साहससद्भावं किमसि प्रिये क्रुद्धा मां चिरसम्बद्धं प्रेक्षस्व सद्भावम् लघुनी गुरु च द्विगुणं यदि चेत् चरणे चरणे कथिता नलिनी पवनाहतास्तरुणास्तरवः कुसुमागमे विहसन्तीव स्याद्द्वितीयं ह्रस्वं सर्वमन्यत् दीर्घं यत्र पादे पादे नीलतोया वै सा मेघवृन्दं वातु विष्किरन्वादि दुस्सह आभादि पादपानां वासः गायत्र्या जातयुह्येता विज्ञेया समवृत्तजाः अत ऊर्ध्वं प्रवक्ष्यामि उष्णिजातिविकल्पनम् गुरुनिधनगतं यदि भवति सदा भवति तु चपला द्रुतगतिरथवा सुरुचिरनयनं तव वदनमिदं
रमणिरतिकरं मम ददजननम् तृतीयं पञ्चमं चैव गुरुर्यत्र तु नैधनं सदा तूष्णीकृते पादे तन्वी सा नामतो यथा प्रियवादवादकः सुवसन्तकालः प्रियकामुक इव मदनं जनयति आद्यमन्दपञ्चमे स्यात् तृतीयमेष च पादतो गुरुनिवै यत्र सा तु कामिनी प्रेक्ष्यागतं माधवं चेष्टः पादपं प्रणुदन् वाति दक्षिणानिलः आद्ये पुनरिह्यान्ति यस्यास्तु गुरुणी द्वे ज्ञेया भ्रमरमाला नाम्ना प्रकथिता सा हंसागमनधीरं काशांशुकविचित्रम् एतच्चरति काले रम्यं सरसितोऽयम् आद्यचतुर्थगते अन्ध्यतमं च गुरु यत्र सदाचरणे सा खलु भोगवती चक्रसनामवधू कान्तसहायिनी निर्मले जले हिन्दति सङ्गता आदौ यदि गुरुनीपादे निधनगतं ज्ञेया मधुकरिका ह्युष्णिह्यभिगदिता एषा प्रियकलता रम्याभरणयुता काले मतजनने जाता कुसुमवती द्वितीयं च चतुर्थं चाप्यन्त्योपान्त्ये तथैव च पादे यत्र गुरूणि स्युः सुभद्रा नाम सा यथा वने शुष्कशृक्षे प्रणष्टपक्षितो ये करेणुकाविहीन उपैति मत्तहस्ते यदि हि गुरूण्यन्ते चरणविधौ त्रीणि तत इह विज्ञेया भवति सुमत्तेयं जलधरसम्भ्रान्तक्षितिधरमूले प्रिययुवती सस्तः प्रविचलितो हस्ते द्वितीयं स तृतीयं तथान्ध्ये गुरूणि चेत् तदा सा मुदिताख्या ध्रुवेयं प्रविभक्ता महामेघवितानं वलाकाकुलबद्धं महाभीमनिनादं विलग्नं गगने यदि चतुर्थमन्त्यं गुरु तथैव षष्ठं भवति सा तु नाम्ना निगदिता मनोज्ञा कुसुमगन्धवाही सलिलरेणुपूर्ण रमणीवादिवातो मनसिजं जनयन् प्रथमे यत्र पादे लघुनी पञ्चमं च कथिता सा तु दीप्ता सततं चेयमुष्णिः पवनः पुष्पहारी अतिशीतः समन्तात् शिशिरेवादिकाले मम शोकं जनयन् आद्यमथ पञ्चमं दीर्घमथ नैधनं यत्र ननु नामदश्चञ्चलगतिस्तु सा मेघमलमुक्तको निर्मलग्रहाकुलः शोभते नभोङ्गने निर्मलकरः शशी एतास्तु जातयो ज्ञेयाः प्रासादिक्यस्थिताश्रयाः अतः परं प्रवक्ष्यामि त्वनुष्टुप् पृथक् लघुनी गुरु च यदि चरणे नियतगतौ कथिता विमलजला विकचाम्बुजहसिते भ्रमरावलिमुखरे बहुनिर्मलसलिले विहगो भ्रमति सरसि यदि खलु पञ्चमकः
पुनरपि चान्तगतः भवति गुरुश्चरणे ललितगति खलु सा कुसुमसुगन्धिते मनसि जदीपने प्रमदवनाङ्गने विलसति हंसवधू यदि च खलु षष्टकाल्लघुगण इहाभितः पुनरपि च सप्तमं लघु भवति सामहि बहुकुसुमशोभिते कमलवनषण्डे सहचरसहायिनी परिसरति हंसिका लघुगण इह षट्को यदि भवति मुखे तु चरणगतिविधौ सा मधुकरसदृशाख्या विविधवनविचारी प्रमदवनसुगन्धिः कुमुदवनविबोधी भ्रमति शरदि वातः यदि खलु पञ्चमगं पुनरपि चान्त्यतमं गुरुचरणे तु भवेद्भवति हि सा नलिनी पुल्लिनतलाङ्गणे कमलनिवासिनी प्रियतमवासगृहं विचरति सा रसिका प्रागपि निधनगतं स्यादथ गुरुसततं यत्र हि चरणविधौ सा खलु भवति नदी हंसकुलसमुदिते सारसयुतमुखरे मत्तमधुकरगणे हिन्दति मधुकरिका अनुष्टुप्जातयूह्येताः प्रावेशिक्यः प्रकीर्तिताः स्त्रीणामुत्तममध्यानाम् अवकृष्टानि बोधत आद्ये चतुर्थमपि चान्त्ये दीर्घानि यत्र चरणे तु प्रावेशिकी तु बृहती स्यात् सा नाम्ना तथैव रुचिराख्या राहुपराहगतशोभं चन्द्रं नभसि समीक्ष्य तारागणोऽपि गुरुशोकस्तेजोश्रुभिरुदति वा यदि पञ्चमं हि स तृतीयं गुरुनिपदान्तरहिते द्वे प्रमितेति सा भवति नाम्ना ह्यवकृष्टजातिरिह पङ्क्तिः घनगर्भमेघपरिक्षिप्तो अरुणप्रभाभिहितशोभः गगनाङ्गने विहरमाणो न विभाति ज्योत्स्नारहितेन्दुः यदि च खलु षष्ठमपि चान्त्ये गुरुरजनाचरणयोगे स्थितिलयकृता तु जगतीयं ननु निगदिता विगतशोका जलधरवितानपिहिताङ्गो रविकिरणजालहतशोभः ग्रहमुखविनर्गतविवर्ण आशुविशत्यस्तगिरिमिन्दुः आद्ये चतुर्थमपि चाष्टमकम् चैकादशं यदि भवेत्तु गुरु सात्रैष्टुभे भवति पादविधौ विश्लोकजातिरवकृष्टगता मेघस्थितोरिविकराभिहतस्तारागणैर्वैधुर्यं गमितः अस्तमुपैत्य अरुणाभिहतश्चन्द्रो नभसि रजनीसहितः आद्ये चतुर्थं दशमं नैधनं चाष्टमं तथा यत्र दीर्घाणि पादे स्युः सा ध्रुवा ललिता स्मृता एष प्रमत्तगजदूनाननो
दीनप्रफुल्लवनवातचालितः पाशाभिबद्धचरणो गजानुगोरिम्येव गजवरः पलायते। यदि पञ्चमं हि सत्तृतीयनैधनं नवमं तृतीयमपि यत्र तादृशं चरणे गुरूणि ननु साधि पूर्विका जगति बुधेर्निगदिता मनोगति। घनसन्ततायतवितानमं परम् अवलम्ब्य रजनीमुखे शशि इह गाढसङ्कुचितमन्दज्योत्स्ना न विराजते समधिकं प्रभाथितः। एतास्तु जातयो ज्ञेया स्थितानां हि प्रयोगजाः इति भारतीये नाट्यशास्त्रे ध्रुवावितिः नाम 32तम अध्यायस्य द्वितीयभागः समाप्तः। धन्यवादः।